ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః వరవరద సర్వజనం మే వశమానయ స్వాహ. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః శివశక్త్యైకరూపిణ్యై ఓం నమః శివాయ. ఓం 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 శ్రీ గురుభ్యో నమః. మురళీచల్ల వేణుగోపాల దత్తాత్రేయ స్వామిని నమః. ఓం శ్యామం జాం ఐం ఓం రాం దూం త్రం గం ఓం నమః శివాయ వేణు దత్తాత్రేయ నమః. ఓం ఐం ద్రౌ బ్రూం శ్రీం వేం దత్తలక్ష్మీదేవ్యై నమ. ఓం హ్రీం రౌం హ్రీం రౌం విష్ణుశక్తయే నమ. కమలాల శ్రీమేరు చక్రమా నమ. ఓం శ్రీమాత్రే నమ. శ్రీ రాజరాజేశ్వరీ దేవ్యై నమ. శ్రీ రాజరాజేశ్వరీ కవచం అధ చతుర్థపటల. పార్వతీ ఉవాచ దేవదేవ మహాదేవ లోకానాం హితకారక యత్సూచితం పురాణాద కిమర్థం న ప్రకాశితం. రాజరాజేశ్వరీ దేవ్యా త్రిపురాయా శుభావహం కవచం యది మే ప్రీతః కథయస్వ వృషధ్వజః. ఈశ్వర ఉవాచ లక్షవారసహస్రాణి వారితాసి పునః పునః శ్రీస్వభావాన్ మహాదేవి పునస్త్వం పరిపృచ్ఛసి. అత్యంతం దుర్లభం గుహ్యం కవచం సర్వకామదం తథాపి కథయామ్యద్య తవ ప్రీత్యా వరాననే. త్రైలోక్యమోహనం నామ త్రిషు లోకేషు దుర్లభం సర్వసౌభాగ్యజననం భోగమోక్షఫలప్రదం. యత్కృత్వా దానవాన్ విష్ణుర్ నిజఘాననుదాసుదారుణాన్ లోకాన్ వితనుతే బ్రహ్మా సంహర్తాహం యతః ప్రియే. ధనాధిపః కుబో కుబేరోపి యతః సర్వే దిగేశ్వరాః నైతత్పరతరం గుహ్యం ప్రతిజానీహి పార్వతీ. వేదశాస్త్రపురాణేషు సారమేతద్వరాననే. పుత్రధారాదిసహితం శిరోదేయం కదంచన నదేయం కవచం గుహ్యం ప్రాణైకంఠగతైరపి శృణు సర్వాంగసుభగే దివ్యం కవచముత్తమం. రాజరాజేశ్వరీ దేవ్యాః కవచస్య రుచిః శివః చందో విరాట్ దేవతా చ మహాత్రిపురసుందరీ. హంసశక్తిః పరాబీజం రమాబీజం చ కీలకం ధర్మార్థకామమోక్షేషు వినియోగః ప్రకీర్తితః. త్రిపురా త్రివిధా పాతు మమ సర్వార్థసిద్ధయే. ఐం క్లీం సౌవదనీ బాలా పాతు సర్వార్థసిద్ధిదా. కంఠం పాతు మహాదేవి శ్రీమత్రిపుర భైరవి. హృదయే అవ్యాన్మహం మహేశాని మహాత్రిపుర సుందరీ. రాజరాజేశ్వరీ విద్యా షోడశీయా మహోదయ. బ్రహ్మారంధ్రే సదా పాతు కమలా పరమేశ్వరి. గిరిరాజసుతాదేవి పాతు నిత్యం చ శీర్షకే. కామబీజం లలాటే అవ్యాత్ వాగ్బీజం కంఠదేశకే. సౌః పాతు తథా పార్శ్వే ప్రణవో బాహుమూలకే. శంభుప్రియా సదా పాతు బాహుదక్షిణ సవ్యయోః. విష్ణుప్రియా సదా పాతు మణిబంధద్వయే తథా. పార్వతీ కరే పాతు నేత్రే నక్షత్రవల్లభః. తో శ్రోత్రే రతిప్రియః పాతు గ్రాణే శక్రః సదావతు. పృష్ఠదేశే సదా పాతు పార్వతీ పరమేశ్వరి. రసౌ శ్వాసే చ నిశ్వాసే పాతాం పరమసిద్ధిదౌ. కామః కామే సదా పాతు పినాకీ లింగగోచరే. పృథ్వీ సర్వాంశకే పాతు పుల్లేకా హృదయేవతు. స్తనౌ
भृगुप्रिया पातु कुक्षौ च सपुरान्तकः नेत्रे वज्रधरः पातु माया वै जठरेवतु पदद्वन्द्वे च सौ पातु ऐं जिह्वानिलयेवतु ह्रीङ्कारः सर्वदा पातु दन्तौस्तयोर्वरानने शीर्षादिपादपर्यन्तम् सर्वाङ्गं भुवनेश्वरी रक्षाहीनं च यस्थानं वर्जितं कवचेन तु तत्सर्वं परमेशानी पातु नित्यं हरिप्रिया आधारे वाग्भः पातु ॐ कामराजो हृदि प्रिये शक्तिकूटं तथा पातु भ्रुवोर्मध्ये च पार्वती शीर्षे कूटत्रयं पातु ललाटे सर्वमन्त्रकः अष्टाविंशतिवर्णेयं मुखवृत्ते सदावतु षोडशीयं महाविद्या ब्रह्मविद्यैव केवला भोगमोक्षप्रदा देवी केवलात्मस्वरूपिणी कामेश्वरी ललाटे अव्यान्मुखेषु भगमालिनी दक्षनेत्रे सदा पातो नित्यक्लिन्ना महोदया भेरुण्डावामनेत्रे व्यात्कर्णे वैग्निवासिनी महाविद्येश्वरी पातु वामकर्णप्रदेशके दक्षनासा पुटे पातो शिवधूते महेश्वरी वामनासा पुटे पातो त्वरिता सर्वसिद्धिदा दक्षगण्डे सदा पातो नित्यं मां कुलसुन्दरी त्रैलोक्य विमला पातु वामगण्डप्रदेशके ओष्ठे नीलपताकाव्याधरे विजयावतो ऊर्ध्वदन्ते सदा पातु देवी मां सर्वमङ्गला अधोदन्तप्रदेशे अव्यान्नित्यां ज्वालां सुमालिनी विचित्रा सर्वदा पातो नित्यं मूर्धनि पार्वती आसां प्रधानभूताया महात्रिपुरसुन्दरी षोडशी सा सदा पातो मुखे वै परमेश्वरी पृष्ठदेशे सदा पातो घोरवस्त्रिविदांश्चते पादयो सर्वदा पातो त्रिपुरा परमेश्वरी अनुदेशे सदा पातु देवी मां त्रिपुरेश्वरी ऊरुद्वये सदा पातु देवी त्रिपुरसुन्दरी त्रिपुरवासिनी देवी कटिदेशे सदावतु त्रिपुराश्रीश्च मां नित्यं गुह्यदेशे सदावतु मूलाधारे सदा पातु देवी त्रिपुरमालिनी नाभौ त्रिपुरसिद्धाव्यात् त्रिपुरा च सदा हृदि ब्रह्मरन्ध्रे सदा पातु महात्रिपुरसुन्दरी आसान्तु मन्त्रबीजानि प्रोक्तस्थानेषु विन्यसेत् पाषाण्डगणमध्ये तु बुद्धो मां परिरक्षतु ब्रह्मव्याद्ब्रह्मसंघाते शिवो मां योगसिद्धये ज्ञानी मां भास्करः पातु मोक्षे नारायणप्रभुः या शक्तिः सर्वभूतानां विद्येति गीयते सा शक्तिः सर्वदा पातु श्रीपुत्रधनसम्पदि अनिमामश्पश्चिमे पातु लघिमा चोत्तरेवतो पूर्वतः पातु महिमा ईशित्वा दक्षिणेवतो वसित्वा वायुनिलये ईशे प्राकाम्य सिद्धिदा मुक्तिसिद्धिस्तथा ज्ञेये पात्विश्चा सिद्धिराक्षसे अधः पातु प्राप्तिसिद्धिर्मोक्षसिद्धिस्तथोर्ध्वके ब्रह्माणि संजयो पातु माहेश्वरी दिवावतु मध्याह्ने पातु कौमारी रात्रौ च शत्रुवल्लभा ब्राह्म्ये मुहूर्तके पातु वैष्णवी सर्वसिद्धिदा निशीधे पातु वाराही चामुण्डा शत्रुविग्रहे महोत्साहे महालक्ष्मी पातु नित्यमहेश्वरी शीर्षे संक्षोभणी पातु तारिणी हृदयेवतो आकर्षिणी शिखायां तो कवचे पातु वश्यदा उन्मादिनी तथा नेत्रे सर्वगात्रे महाङ्कुश त्रिखण्डाभुजयो पातु
बीजे बीजस्वरूपिणी खेचरी पादयो पातु योनिमुद्रा च सर्वतः सवा सकामाकर्षणरूपाव्यात् सदाकर्षणकर्मणि बुद्ध्याकर्षणरूपाव्यात् परबुद्धिविकर्षणे अहंकारे सदा पातु अहंकार विकर्षिणी विकर्षणी शब्दाकर्षण रूपावाप्यरूपा अव्यात् शब्दाकर्षण कर्मणि स्पर्शाकर्षण रूपा रूपा मां पातु स्पर्शन कर्मणि रूपाकर्षण रूपाव्यात् पररूप विकर्षणे रसाकर्षण रूपाव्यात् रसे वै परमेश्वरी गंधाकर्षण रूपा मां पातु गंधे च सर्वदा चित्ताकर्षण रूपा मां पायादाकृष्टि कर्मणि धैर्याकर्षण रूपा रूपात् पातु धैर्य विधौ सदा नृत्याकर्षण रूपाव्याज्ञानाकर्षण रूप कर्मणि नामाकर्षण रूपा नाम नाम व्याहरणे सदा बीजाकर्षण रूपा मां सर्व बीज प्ररोपणे परजीवाकर्षणे पातु आत्माकर्षण रूपिणी अमृताकर्षणी पातु अमृतीकरणी सदा शरीराकर्षणी पातु सदा शरीर रक्षणे अनंग कुसुमा पातु पुरतः सर्वकर्मणि अनंग मेखला पातु पृष्ठतः परमेश्वरी अनंग मदना पातु वामतो मे महेश्वरी दक्षिणे सर्वदा पातु अनंग मदनातुरा नित्यं चानंगरेखाव्याबोर्ध्वं मम सदा प्रिये अनंग वेगिनी पातु अधो परमेश्वरी सदानंगांकुशा नित्यं पातु मां दिक्षु सर्वदा अनंगमालिनी पातो विदिक्षु मम सर्वदा सर्वसंक्षोभिणी चोद्दे पातु मां जगदीश्वरी सर्वविद्राविणी साधु दिक्षु दिक्षु सर्वविकर्षिणी सर्वाह्लादकरी शक्तिर्विदिक्षु परिरक्षतु सर्वसंमोहिनी पातु समन्तात् परमेश्वरी अंतर्बहिश्च मां पातु सर्वस्तंभन कर्मणि तथैव पातु मां नित्यमाकाशे सर्वजृम्भणी पाताले चैव मां पातु सर्ववश्यकरी तथा देवलोके सदा पातु सर्वरञ्जनकारिणी सर्वोन्मादनशक्तिर्मां भूतले परिरक्षतु सर्वार्धसाधनी शक्तिः पायाद्भूतगणालये सिद्धानामालये पातु सर्वसम्पत्तिपूरणी राक्षसानां च यक्षाणां सर्वमन्त्रमयी गृहे असुराणां निवासेतु सर्वद्वन्द्वक्षयङ्करे सर्वसिद्धिप्रदा देवी पातु राजगृहे सदा सर्वसम्पत्प्रदा पातु स्वगृहे सर्वसम्पदे सर्वप्रियङ्करे पातु सर्वलोकेषु सर्वदा सर्वमङ्गलकार्ये व्यात् सर्वमङ्गलकारिणे सर्वकामप्रदा देवी सर्वकार्येषु सर्वदा ऐश्वर्ये सर्वदा पातु सर्वैश्वर्यप्रदायिनी सर्वमृत्युप्रशमनी पायान्नित्यं यमालये सर्वारम्भे सदा पातु सर्वविघ्नविनाशिनी देहसौन्दर्यकाले तु पातु सर्वाङ्गसुन्दरी सर्वसौभाग्यकाले तु सर्वसौभाग्यदायिनी सर्वज्ञा च गृहे पातु सर्वशक्तिमयी रणे सर्वैश्वर्यप्रदा मार्गे सर्वज्ञानमयी जले सर्वव्याधिषु सर्वत्र सर्वव्याधिविनाशिनी पर्वते पातु प्रबला सर्वाधारस्वरूपिणी सर्वपापहरा पातु सर्वकर्मसु सर्वदा सर्वानन्दकरी देवी नानासुकृतगोचरे सर्ववैरिभये पातु सर्वरक्षास्वरूपिणी सर्वसङ्कल्पकार्येषु सर्वेप्सितफलप्रदा वसिनी वश्य कार्येषु कामेशी स्तम्भनेवतु मोहने मोहिनी पातु विमलोच्चाटनेवतु अरुणा पातु मां वाजे जयिनी जल्पकर्मणि अवेश्वरी काम्यकार्ये कौली भेद कर्मणि लुम्बणे सर्वदा पान्तु शरः पञ्चमहेश्वरी धनुर्मोह विदौ पादो पाशस्तु पश्य कर्मणि
महातेजोमयः पातु स्तम्भने मां तथाज्ञकुशः सर्वज्ञा हृदये पातो नित्यकृत्या च शीर्षके अनादिबोधिका पातो नित्यं शिखा प्रदेशके कवचे मां स्वतन्त्राव्यान्नेत्रे नित्यमलुप्तिका नित्यमलुप्तिका अचिन्त्य शक्तिरस्तेषुपायात् परमसिद्धिदा कामेश्वरी रतौ पातो युद्धे वज्रेश्वरी तथा नित्यं पातु महेशानी श्रीकामे भगमालिनी रसे रूपे च गन्धे च शब्दे स्पर्शे च पातु मां सर्वानन्दमयी देवी महात्रिपुरसुन्दरी ईशाने वटुकः पातु आग्नेयां योगिनी गणः स्वगसृज्ञा समेधोऽस्ति मज्जा शुक्राणि पान्तु नः क्षेत्रे सोनैरुते पातु गणेशो वायुमन्दिरे मातङ्गवनिता पातु शेषिका कुलसुन्दरी शक्तिर्मां सर्वदा पातु मूलाधारनिवासिनी इतीदं कवचं देवी त्रिषु लोकेषु दुर्लभम् यन्नोक्तं तामरे तन्त्रे यन्नोक्तं रुद्रयामले सर्वतन्त्रेषु यन्नोक्तं गन्धर्वे प्रकटे कृतं तव प्रीत्या महादेवी गोपनीयं प्रयत्नतः तव नाम्नि स्मृते देवी सर्वयज्ञफलं लभेत् सर्वत्रैव जयप्राप्तिर्वाञ्छा सर्वत्र सिद्ध्यति नाम्नः शतगुणं स्तोत्रं व्याख्यानं चापि तच्छ्रुतम् तस्माच्छतगुणं ध्यानं ध्यानाच्छतगुणो मनुः मंत्राच्छतगुणं देवी कवचं ते मयोदितं यस्मै कस्मै न दातव्यं सुगोप्यमतिदुर्लभं न देयं परशिष्याय कृपणाय सुरेश्वरी विष्याय भक्तिहीनाय चुम्बकाय तथैव च गुरुभक्तिविहीनाय परहिंसारताय च निंदकाय कुशीलाय धाम्बिकाय महेश्वरी अभक्तेभ्योऽपि पुत्रेभ्यो दत्ता दत्वा मृत्युमवाप्नुयात् यो ददाति निषिद्धेभ्यः कवचं मन्मुखाच्युतं तस्य नश्यन्ति देवेशि विद्यायुक्कीर्तिसञ्चयाः तं हिंसन्ति च योगिन्यो मदीयशासनात् प्रिये परे नरकमाप्नोति जन्मकोटिशतानि च सर्वलक्षणयुक्ताय मन्त्रयन्त्ररताय च शिष्याय शान्तचित्ताय गुरुभक्तिरताय च उदके लवणं लीनं यथा भवति पार्वती मनो भवति वै लीनं पादयो श्रीगुरोः प्रिये देयं महद्गुह्यं कृपया चाति दुर्लभं गुरोः पादप्रसादेन श्रीविद्या यदि लभ्यते तथैव कवचं देवी त्रिषु लोकेषु दुर्लभं स च देवो हरः साक्षात् तत्पत्नी परमेश्वरी प्रमादादपि देवेशि गुरो श्रीगुरोर्नामनादधेत् यस्य भक्तिर्गुरौ नित्यं वर्तते देववत्प्रिये तस्य मन्त्रस्य यन्त्रस्य सिद्धिर्भवति नान्यथा कवचस्य तदा सिद्धिर्गुटिकायाश्च सुन्दरी इदं कवचमज्ञात्वा यो जपे सुन्दरी परां नवलक्षं प्रजप्यापि प्रजत्वापि तस्य विद्या न सेध्यते शुचिः सभाहितो भूत्वा भक्तिश्रद्धा समन्वितः सर्वभूतालये सुप्ते निशायामद्धरात्रके केतुयुक्तो महेशानि निर्जने पशुवज्जिते रक्तासनोपविष्टस्तु रक्ताभरणभूषितः ताम्बूलपूरितमुखो धूपामोदसुगन्धितः संस्थाप्य वामभागे तु शक्तिं स्वामी परायणां रक्तवस्त्रपरिधानां शिवमन्त्रधरां शुभां या शक्तिः सा महादेवी हररूपस्तु साधकः अन्योन्यचिंतना देवी देवत्वमुपजायते शक्तियुक्तो यजेद्देवी श्रीचक्रे लक्षणान्विते पुष्पाञ्जलित्रयं दे देव्यै
मूलमन्त्रेण दापये भोगैश्च मधुपर्काद्यैस्ताम्बूलाद्यैः सुवासितैः पूजयित्वा महादेवीं पूजकोटिफलं लभेत् पूर्वोक्तन्यासमेवास्मिन् समये च प्रविन्यसेत् आत्मानं परमं ध्यायेत् दिव्यश्रीभिरलङ्कृतं दिव्यं मूर्ध्निं महच्छत्रं सहस्रदलनिर्मितं सुधावर्षि मुखाम्भोजं सस्मितं दिव्यवक्षसं परमानन्दसन्दोहमुदितं परमाव्ययम् दिव्यालंकार वस्त्राढ्यम दिव्यमाल्यानुलेपितं दिव्यासन समासीनं दिव्यभोग विभोगिनं सर्वगं सर्वभूतेशं सृष्टिस्थित्यन्तकारिणं निर्लेपं निर्मलं शान्तं सर्वव्यापिनमीश्वरं ततो देवी हृदं भोजे ध्यायेत् तद्गतमानसः जबाकुसुमसङ्काशां बालार्ककिरणारुणां रक्तपद्मसमासीनां रक्ताभरणभूषितां रक्तवस्त्रपरिधानां पूर्णचन्द्रनिभाननां सैवाहमित्यभेदेन दैत्यहीनं विचिन्तयेत् अद्वैतानन्दभावेन साधकः परमात्मनः छायया सोडया व्याप्तं जगदेतच्छराचरं भावनावशसम्पन्नो भावयेद्भावतः परम् एवं चिन्ता परस्यासु सिद्धयोष्टौ भवन्ति सम्प्राप्य विपुलान् भोगान् राज्यास्पदं च भूतले पदमवाप्याध विहरे नन्दने वने ऊर्वशी प्रमुखाभिश्च स्वेच्छया दिव्यभोगवान् तदाप्नोति परमं स्थानं दुरापं त्रिदशैरपि ततस्तु कवचं दिव्यं पठेदेकमनाः प्रिये तस्य सर्वार्थसिद्धिः सिद्धिस्यान्नात्र कार्या विचारणा इदं रहस्यं परं स्वश्चयनं महत् सर्वेषामेव हिंस्राणां धाकिनीं महेश्वरी निशाचरगणानां च वारणं नाशनं तथा आयुर्बलप्रदं नित्यं पुष्टिपुष्टिसुभावहं नारीणां मृतवत्सानां गुणवत्सुतदायकम् भूत्यासूतिगृहस्यापि बालग्रहनिवारणं विशदस्युग्रहाणां च सदा शान्तिविवर्धनं विषशस्त्राग्निरुद्राणां वारणं जयदं युधे जले स्थले तदाकाशे सर्वोत्पातेषु सर्वदा त्रैलोक्यवासिनीनामेव सर्वमङ्गलदायकं सकृद्यस्तु पठेद्देवी कवचं देवदुर्लभम् अयमेधफलं तस्य भवत्येव संशयः नित्यं यस्तु पठेद्देवी शृणुयाद्वा समाहितः स सर्वान् लभते कामान् परे देवी पुरं व्रजेत् संग्रामे च जये शत्रून् मातङ्गानिव केसरी दहेत् तृणं यथा वह्निस्तथा शत्रून् जयेत् सदा नास्त्राणि तस्य शस्त्राणि शरीरे प्रभवन्ति च तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि यानि च माल्यानि कुसुमानि वा सुखदानि भवन्ति परामुखा यान्ति विना युद्धेन पार्वती व्याधिस्तस्य कदाचित्तु दुःखं नास्ति कदाचन गतिस्तस्यैव सर्वत्र वायोस्तुल्या सदा भवेत् दीर्घायुः कामभोगीशो धनधान्यसमृद्धिमान् जितव्याधिरूपवान् स्यात् गुणवान् अभिजायते चातुर्वर्ग्यं करे तस्य भवत्येव न संशयः अन्यस्य पल्लभक्षो वै पुत्रधारकुलान्वितः इह लोके सुखं भुक्त्वा परे मुक्तो भविष्यति न तस्य दुर्गतिर्देवी कदाचिदपि जायते दुर्ग्रहा सुग्रहा यान्ति वशं गच्छन्ति मानवाः
न तस्य विघ्नो भवति न शोको भुवि जायते वेतालाश्च पिशाचाश्च राक्षसाश्च भयानकाः ते सर्वे विलयं यान्ति कवचस्यास्य कीर्तनात् तस्यैव शत्रवो देवी चिन्तामात्रप्रयोगतः विनश्यन्ति न सन्देहो योगिन्यो भक्षयन्ति तान् शान्तिकादीनि कर्माणि मारणोच्चाटनानि च वसो मात्रेण देवेशि तस्य सिद्ध्यन्ति भूतले न पापैर्लिप्यते देवी मोहोग्रैस्तु सुदारुणैः न कालस्य वशं गच्छेन् न जरा न च दुःखिता तत्र देशे न दुर्भिक्षं न च मारी प्रवर्तते न रोगास्तत्र जायन्ते नोत्पाता प्रभवन्ति च विविधाश्चैव योगिन्यस्तस्य साधकसन्निधौ शान्ति चैव प्रयच्छन्ति रक्षन्ति पुत्रवः सदा सर्वदा च सुखप्राप्तिः सर्वतीर्थफलं भवे लभेत् नानेन सदृशः कश्चित् साधको भुवि जायते सुरासुरमनुष्याणां तत्त्वरूपसुखावघा येन विज्ञातमात्रेण स्मृतेनैव च सुन्दरी अर्थयान् लभते कामान् मुक्तिस्थानं च गच्छति सर्वलक्षणहीनोऽपि स्मरणात् कलुषापहः अहो कवचमाहात्म्य पठमानस्य नित्यशः विनापि योगचर्येण योगिनां समतां व्रजेत् भूर्जत्वचि समालिख्य चक्रं तत्त्वविनिर्मितं मध्ये त्रिकोणं संलिख्य साध्यसाधकयोर्लिपिं तद्भूर्जे मूलमन्त्रं च मातृकार्ण्येन वेष्टयेत् अगुरुद्रवमिश्रेण चन्दनेन सुगन्धिना एतद्यन्त्रं महादेवी सुरासुरसुदुर्लभम् रोचनाकुडकुमेनैव तद्बाह्ये कवचं लिखेत् श्वेतसूत्रेण संवेष्ट्य लाक्षया परिवेष्टयेत् पंचामृतै पंचगव्यै स्नापयित्वा सुबेहनी संपूज्य देवी रूपां तां गुटिकां सर्वकामदां प्राणप्रतिष्ठा मन्त्रेण प्राणांस्तत्र निवेशयेत् चारुणा शाक्तकुम्भेन भूषितां योनिमुद्रया अन्तर्योनिं ततो ध्यात्वा तत्र संस्थापयेत् बुधः एषा तु गुटिका देवी कण्ठलग्नाधनप्रदा हेक्षे वश्यकरी देवी कक्ष्यां स्तम्भनकारिणी बद्धा वामभुजे चैव वैरिपक्षविनाशिनी जठरे रोगशमनी पुत्रदा हृदि संस्थिता विद्याकरी ललाटस्था शिखायां तु यशप्रदा दक्षिणे बाहुमूले वै यदि तिष्ठति सर्वदा तदा सर्वार्थसिद्धिः स्यात् यज्जन्मानसि वर्तते सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः न शक्नोमि प्रभावं हि कथितुं कवचस्य वै एतत्तु कवचेनैव पठनं साधनं प्रिये कथितं मे तव स्नेहात् गोपनीय सदा भुवि इति श्रीराजराजेश्वरी कवचं सम्पूर्णम् इति श्रीगन्धर्वतन्त्रे महात्रिपुरसुन्दरी त्रैलोक्यमोहनाख्यः चतुर्थपटलः नाल्गौ सम्पूर्णम्। ओम श्रीराजराजेश्वरी देव्यै नमः। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ओम नमः शिवाय। ओम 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 श्रीराजराजेश्वरी देव्यै नमः। शुभं भूयात् लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति। ఈ రాజరాజేశ్వరి కవచాన్ని విన్న వాళ్లకు ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది. వాళ్ళకు జరగనిదనేటటువంటిది ఏదీ ఉండదు. వాళ్ళ సదనాలలో ఎల్లప్పుడూ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలిగి సుఖశాంతులు వర్ధిల్లుతూ ఉంటాయి. ఆ తల్లి ఎల్లప్పుడూ వారిని కాపాడుతూ ఉంటుంది. ఆ తల్లి యొక్క అనుగ్రహం వారికి ఎల్లప్పుడూ లభిస్తుంది. కాబట్టి ఈ స్తోత్రాన్ని వింటూ ఉన్నట్టయితే, ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే
వారికి ఎలాంటి ఆపదలు లేకుండా ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది. తథా శుభం భూయాత్.